ओम श्री गुरुभ्यो नमः। हरिः ओम। तस्य ओदनस्य बृहस्पतिः शिरो ब्रह्मा मुखम् द्यावा पृथिवी श्रोत्रे सूर्या चन्द्रमसा वक्षिणी सप्त ऋषयः प्राणापानाः चक्षुर्मुसलङ्कामा उलूखलम् दितिशूर्पमदेतिः शूर्पग्राही वातोपा आविनक अश्वाः कणाक्कावस्तण्डूला मशकास्तुषाः कब्रूफलीकरणाः शरोभ्रम् श्याममयोऽस्य मांसा नीलोहितमस्य लोहितम् त्रपोभस्माहरेतं वर्णः पुष्करमस्य गन्धः खलः पात्रं स्फ्यावं सा आवेशे अनोक्ये आन्त्राणि जत्रवो गुदा आवरत्राः इयमेव पृथिवी कुम्भी भवतेराध्यामानस्योदनस्याद्यौरपिधानम् सेताः पश्यवस्सिकता उबध्यम् ऋतं हस्तावने जनम् कुल्योपासेचनम् ऋचा कुम्भ्यधिहितार्पिज्येन प्रेषेता ब्रह्मणा परे गृहीता साम्ना पर्योढा बृहदायवनं रथन्तरं दर्वेः ऋतवः पक्तारा आर्तवाः समिन्धते चरुं पञ्चाबिलमुखं घर्मोऽभिन्धे ओदनेन यज्ञवचः सर्वे लोकाः समाप्याः यस्मिन् समुद्रोद्यौर्भूमिस्त्रयो वरः परं श्रिताः यस्य देवा अकल्पन्तोच्छिष्टे षडशीतयाः तन्त्वो ओदनस्य पृच्छामि यो अस्य महिमा महान् स य ओदनस्य महिमानं विद्यात् नाल्प इति ब्रूयान्नानुपसेचन इति नेदञ्च किञ्चेते यावद्दाताभिमनस्येता तन्नाते वदेत ब्रह्मवादिनो वदन्ति पराञ्चमोदनं प्राशेः प्रत्यञ्चामिते त्वमोदनं प्राशेस्त्वामोदना इति पराञ्चं चैनं प्राशेः प्राणास्त्वा आहास्यन्तेत्येनमाह प्रत्यञ्चं चैनं प्राशेरपानास्त्वा आहास्यन्तेत्येनमाह नैवाहमोदनं न मामोदनः ओदन एवोदनं प्राशीत ततश्चैनमन्येन शीर्ष्णात् प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् ज्येष्ठतस्ते प्रजामरिष्यतेत्येनमाह तं वा अहं नार्वाञ्चं न पराञ्चं न प्रत्यञ्चं बृहस्पतेन शीर्ष्णा तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनुः सर्वाङ्ग एव सर्वापरुः सर्वातनुः सम्भवते य एवं वेद ततश्चैनमन्याभ्यां श्रोत्राभ्यां प्राशेर्याभ्यां चैतं पूर्वऋषयः प्राश्नन् बधिरो भविष्यसेत्येनमाह
तं वा अहं नार्वाञ्चं न पराञ्चं न प्रत्यञ्चं द्या वा पृथिवेभ्यां श्रोत्राभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्याभ्यामक्षेभ्यां प्राशेर्याभ्यां चैतं पूर्वऋषयः प्राश्नन् अन्धो भविष्यसेत्येनमाह तं वा अहं नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं सूर्याचन्द्रमसाभ्यामक्षेभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्येन मुखेन प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् मुखतस्ते प्रजामरिष्यतेत्येनमाह तं वा अहं नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं ब्रह्मणा मुखेन तेनैनं प्राशिषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्यया जिह्वया प्राशेर्यया चैतं पूर्वऋषयः प्राश्नन् जिह्वा ते मरिष्यतेत्येनमाह तं वा अहं नार्वाञ्चं न पराञ्चं न प्रत्यञ्चं अग्नेर्जिह्वया तयैनं प्राशिषं तयैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवति य एवं वेद ततश्चैनमन्यैर्दन्तैः प्राशेर्यैश्चैतं पूर्वऋषयः प्राश्नन् दन्तास्ते शत्स्यन्तीत्येनमाह तं वा अहं नार्वाञ्चं न पराञ्चं न प्रत्यञ्चं ऋतभिर्दन्तैः तैरेनं प्राशिषं तैरेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्यैः प्राणापानैः प्राशेर्यैश्चैतं पूर्वऋषयः प्राश्नन् प्राणापानास्त्वाहास्यन्तीत्येनमाह तं वा अहं नार्वाञ्चं न पराञ्चं न प्रत्यञ्चं सप्तर्षिभिः प्राणापानैः तैरेनं प्राशिषं तैरेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवति य एवं वेद ततश्चैनमन्येन व्यचसा प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् राजयक्ष्मस्त्वा हनिष्यतीत्येनमाह
तं वा अहं नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं अन्तरिक्षेण व्यचसा तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्येन पृष्ठेन प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् विद्युत्वा आहनिष्यतेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं दिवा पृष्ठेन तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्येनो रसा प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् कृष्यानरास्यसेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं पृथिव्योरसा तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्येनोदरेण प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् उदरदारस्त्वा आहनिष्यतेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं सत्येनोदरेण तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्येनावस्थिना प्राशेर्येण चैतं पूर्वऋषयः प्राश्नन् अप्सुमारिष्यसेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं समुद्रेणावस्थिना तेनैनं प्राशेषं तेनैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्याभ्यामूरुभ्यां प्राशेर्याभ्यां चैतं पूर्वऋषयः प्राश्नन् ऊरोते मरिष्यता इत्येनमः तं वा अहं नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं मित्रावरुणयोरुभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वपरः सर्वतनोः सर्वाङ्ग एव सर्वपरः सर्वतनोः सम्भवति य एवं वेद ततश्चैनमन्याभ्यामष्ठीवद्भ्यां प्राशेर्याभ्यां चैतं पूर्वऋषयः प्राश्नन् श्रामो भविष्यसेत्येनमः तं वा अहं नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चं त्वष्टोरष्ठेवद्भ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम्
एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्याभ्यां पादाभ्यां प्राशेर्याभ्यां चैतं पूर्वा ऋषयः प्राश्नन् बहुचारे भविष्यसेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् अश्विनोः पादाभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्याभ्यां प्रपदाभ्यां प्राशेर्याभ्यां चैतं पूर्वा ऋषयः प्राश्नन् सर्पस्त्वा आहनिष्यतेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् सवितुः प्रपदाभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्याभ्यां हस्ताभ्यां प्राशेर्याभ्यां चैतं पूर्वा ऋषयः प्राश्नन् ब्राह्मणं हनिष्यसेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् ऋतस्या हस्ताभ्यां ताभ्यामेनं प्राशेषं ताभ्यामेनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद ततश्चैनमन्यया अप्रतिष्ठया प्राशेर्यया चैतं पूर्वा ऋषयः प्राश्नन् अप्रतिष्ठानो नायतनो मरिष्यसेत्येनमः तं वा आहन्नार्वाञ्चन्न पराञ्चन्न प्रत्यञ्चम् सत्ये प्रतिष्ठाय तयैनं प्राशेषं तयैनमजीगमम् एष वा ओदनः सर्वाङ्गः सर्वापरुः सर्वातनोः सर्वाङ्ग एव सर्वापरुः सर्वातनोः सम्भवते य एवं वेद एतद्वै ब्रध्नस्याविष्टपं यदोदनः ब्रध्नलोको भवति ब्रध्नस्याविष्टपे श्रयते य एवं वेद एतस्माद्वा ओदनात्रयस्त्रिंशतं लोकान् निरामिमीत प्रजापतिः तेषां प्रज्ञानाय यज्ञमासृजत स य एवं विदुष उपद्रष्टा भवति प्राणं रोणद्धे न च प्राणं रुणद्धे सर्वज्ञानिं जीयते न च सर्वज्ञानिं जीयते पुरैनं जरसः प्राणो जहाते प्राणाय नमो यस्य सर्वमिदं वशे यो भूतः सर्वस्येश्वरो यस्मिन् सर्वं प्रतिष्ठितं नमस्ते प्राणाक्रन्दाय नमस्ते स्तन इत्नवे नमस्ते प्राणविद्युते नमस्ते प्राणावर्षते यत्प्राणस्तन इत्नुना अभिक्रन्दत्योषधीः प्रवेयन्ते गर्भान् दधतेऽथो बह्वीर्विजायन्ते
यत्प्राणऋतावागतेभिक्रन्दत्योषधेः सर्वं तदा प्रमोदते यत्किञ्च भूम्यामधे यदा प्राणो अभ्यवर्षेद्वर्षेण पृथिवीं महीं पशवस्तत्प्रमोदन्ते महो वैनो भविष्यति अभिवृष्टा ओषधयः प्राणेन समावादिरन्न आयुर्वैनः प्राते एतरः सर्वानः सुरभिरकः नमस्ते अस्त्वायते नमो अस्तु परायते नमस्ते प्राणातिष्ठता आसे एनायोतते नमः नमस्ते प्राणते नमो अस्त्वपानते पराचेनायते नमः प्रतीचेनायते नमः सर्वस्मै त इदं नमः याते प्राणप्रेया तनुर्योते प्राणप्रेयसे अथो यद्भे एष जन्तव तस्य नो धेहि जीवसे प्राणः प्रजा अनुवस्ते पिता पुत्रमिव प्रियं प्राणो ह सर्वस्येश्वरो यच्च प्राणते यच्च न प्राणो मृत्युः प्राणस्तक्मा प्राणं देव उपासते प्राणो ह सत्यवादिनामुत्तमे लोक आदधत प्राणो विराट् प्राणो देष्ट्रे प्राणं सर्व उपासते प्राणो ह सूर्यश्चन्द्रमाः प्राणमाहुः प्रजापतिं प्राणापानो व्रीहिर्यवावनड्वान् प्राण उच्यते यवेह प्राण आहेतोपानो व्रीहिरुच्यते अपानते प्राणते पुरुषो गर्भे अन्तरा यदा त्वं प्राणजिन्वस्यथा सजायते पुनः प्राणमाहुर्मातरिश्वानं वातो ओह प्राण उच्यते प्राणेह भूतं भव्यं च प्राणे सर्वं प्रतिष्ठितम् अथर्वणैराङ्गिरसेर्देवीर्मनुष्यजा उत ओषधयः प्रजायन्ते यदा त्वं प्राणजिन्वसे यदा प्राणो अभ्यवर्षेद्वर्षेण पृथिवीं महीं ओषधयः प्रजायन्तेऽथो याः काश्च विरुधाः यस्ते प्राणेदं वेद यस्मिंश्चासि प्रतिष्ठितः सर्वे तस्मै बलिं हरानामुष्मिन् लोक उत्तमे यथा प्राणबलिहृतस्तुभ्यं सर्वाः प्रजा इमाः एवा तस्मै बलिं हरान्यस्त्वा शृण्वत्सुश्रवः अन्तर्गर्भश्चरति देवतां स्वाभूतो भूतः स वो जायते पुनः स भूतो भव्यं भविष्यत्पिता पुत्रं प्रवेवेश शचेभिः एकं पादं नोत्खिदति सलीलाद्धं स उच्चरन् यदङ्गसत्तमुत्खिदेनैवाद्यनश्वस्यान्नरात्रेनाहस्यान्नव्युच्छेत् कदाचन अष्टाचक्रं वर्तत एकनेमिसहस्राक्षरं प्रपुरो निपश्च अर्धेन विश्वं भुवनं जजानाय तस्यार्धं कतमस्य केतुः यो अस्य विश्वजन्मना एषे विश्वस्य चेष्टतः अन्येषु क्षिप्रधन्वने तस्मै प्राणा नमोऽस्तु ते
यो अस्य सर्वजन्मना ईशे सर्वस्याचेष्टतः अतन्द्रो ब्रह्मणाधीरः प्राणो मानो तिष्ठतो ऊर्ध्वः सुप्तेषु जागार ननु तिर्यं निपद्यते न सुप्तमस्य सुप्तेष्वनु शुश्रावा कश्चन प्राणामामत्पर्यावृतो न मदन्यो भविष्यसे अपाङ्गर्भमिव जीवसे प्राणाबध्नामि त्वामये। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।